श्रीसूक्तम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवशकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलीतवश मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः कर्णीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रीकनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणीतानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द
मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रम् भूत्यैव भवेन्मम भुजङ्गशयाङ्गनाया बहवन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाधिनि मन्मथेन मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दद्याद्दयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्भुवाः इष्टाविशिष्टमतयोऽपि ययादयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टे प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करवेष्टिरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितिः प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतभद्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्घस्तिभिः कनककुम्भमुखावसृष्ट सुर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं
करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुणतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्य विरचितं कनकधारास्तोत्रं सम्पूर्णम्। श्रीशीतलाकवचं पार्वत्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रविशारद शीतलाकवचं ब्रूहि सर्वभूतोपकारकं वद शीघ्रं महादेव कृपां कुरु ममोपरि इति देव्याः वचो श्रुत्वा क्षणं ध्यात्वा महेश्वरः उवाच वचनं प्रीत्या तत्शृणुष्व मम प्रिये शीतलाकवचं दिव्यं शृणुमत्प्राणवल्लभे। ईश्वर उवाच शीतलासार सर्वस्वं कवचं मन्त्रगर्भितं कवचं विना जपेद्यो वै नैव सिद्धयन्ति कलौ धारणादस्य मन्त्रस्य सर्वरक्षाकरन्नृणां विनियोगः कवचस्यास्य देवेशि ऋषिर्प्रोक्तो महेश्वरः छन्दोनुष्टुं कथितं च देवता शीतला स्मृता लक्ष्मीबीजं रमाशक्तिः तारं कीलकमीरितं लूताविस्फोटकादीनि शान्त्यर्थे परिकीर्तितः विनियोगः प्रकुर्वीत पठेदेकाग्रमानसः विनियोगः ॐ अस्य शीतलाकवचस्य श्रीमहेश्वर ऋषिः अनुष्टुप् छन्दः श्रीशीतला भगवती देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं लूताविस्फोटकादि शान्त्यर्थे पाठे विनियोगः ऋष्यादिन्यासः श्रीमहेश्वर ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला भगवती देवतायै नमः हृदि श्रीबीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ ॐ कीलकाय नमः पादयो लूताविस्फोटकादिशान्त्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे ध्यानम् उद्यत्सूर्यनिभां नवेन्दुमुकुटां सूर्याग्निनेत्रोज्ज्वलां नानागन्धविलेपनां मृदुतनुं दिव्याम्बरालङ्कृतां दोर्भ्यां सन्दधतीं वराभययुगं वाहे स्थितां रासभे भक्ताभीष्टफलप्रदां भगवतीं श्रीशीतलां त्वां भजे। अथ कवचमूलपाठः। ॐ शीतला पातु मे प्राणे रुनके पातु चापाने समाने झुनुकी पातु उदाने पातु मंदला व्याने च सेढला पातु मनुर्मे शांकरी तथा पातु मामिन्द्रियान् सर्वान् श्रीदुर्गा विन्ध्यवासिनी। ॐ मम पातु शिरो दुर्गा कमला पातु मस्तकम् ह्रीं मे पातु भ्रुवोर्मध्ये भवानी भुवनेश्वरी पातु मे मधुमती देवी ओंकारं भ्रकुटिद्वयं नासिकां शारदा पातु तमसा वर्तमसंयुतं नेत्रौ ज्वालामुखी पातु भीषणा पातु श्रुतिर्मे कपोलौ कालिका पातु सुमुखी पातु चोष्ठयोः सन्ध्ययोः त्रिपुरा पातु दन्ते च रक्तदन्तिका जिह्वां सरस्वती पातु तालुके वाग्वादिनी कंठे पातु तु मातंगे ग्रीवायां भद्रकालिका स्कन्धौ च पातु मे छिन्ना
कमुके स्कन्दमातरः बाहुयुग्मौ च मे पातु श्रीदेवी बगलामुखी करौ मे भैरवी पातु पृष्ठे पातु धनुर्धरी वक्षः स्थले च मे पातु दुर्गा महिषमर्दिनी हृदये ललिता पातु कुक्षौ पातु मघेश्वरी पार्श्वौ च गिरिजा पातु चान्नपूर्णा तु चोदरं नाभिं नारायणी पातु कटिं मे सर्वमङ्गला जङ्घयोर्मे सदा पातु देवी कात्यायनी पुरा ब्रह्माणि शिशनं पातु वृषणं पातु कपालिनी गुह्यं गुह्येश्वरी पातु जानुनोर्जगदीश्वरी पातु गुल्फौ तु कौमारी पादपृष्ठं तु वैष्णवी वाराही पातु पादाग्रे ऐन्द्राणी सर्वमर्मसु मार्गे रक्षतु चामुण्डा वने तु वनवासिनी जले च विजया रक्षेत् वह्नौ मे च पराजिता रणे क्षेमकरी रक्षेत् सर्वत्र सर्वमङ्गला भवानी पातु बन्धून्मे भार्या रक्षतु चाम्बिका पुत्रान् रक्षतु माहेन्द्री कन्यकां पातु शाम्भवी गृहेषु सर्वकल्याणी पातु नित्यं महेश्वरी पूर्वे कादम्बरी पातु वह्नौ शुक्लेश्वरी तथा दक्षिणे करालिनी पातु प्रेतारूढा तु नैऋते पाशहस्ता पश्चिमे पातु वायव्ये मृगवाहिनी पातु मे चोत्तरे देवी यक्षिणी सिंहवाहिनी ईशाने शूलिनी पातु ऊर्ध्वे च खगगामिनी अधस्ताद्वैष्णवी पातु सर्वत्र नारसिंहिका प्रभाते सुन्दरी पातु मध्याह्ने जगदम्बिका सायाह्ने चण्डिका पातु निशीथेऽत्र निशाचरी निशान्ते खेचरी पातु सर्वदा दिव्ययोगिनी वायौ मां पातु वेताली वाहने वज्रधारिणी सिंहासने पातु शय्यां च भगमालिनी सर्वरोगेषु मां पातु कालरात्रिस्वरूपिणी यक्षेभ्यो यक्षिणी पातु राक्षसे डाकिनी तथा भूतप्रेतपिशाचेभ्यो हाकिनी पातु मां सदा मन्त्रं मन्त्राभिचारेषु शाकिनी पातु मां सदा सर्वत्र सर्वदा पातु श्रीदेवी गिरिजात्मका इत्येतत् कथितं गुह्यं शीतलाकवचमुत्तमम् फलश्रुतिः ब्रह्मराक्षसवेतालाः कूष्माण्डादानवादयः विस्फोटकभयं नास्ति पठनाद्धारणाद्यदि अष्टसिद्धिप्रदं नित्यं धारणात् कवचस्य तु सहस्रपठनात् सिद्धिः सर्वकार्यार्थसिद्धिदं तदर्धं वा पठेदेकाग्रमानसः अश्वमेधसहस्रस्य फलमाप्नोति मानवः शीतलाग्रे पठेद्यो वै देवी भक्तैकमानसः शीतला रक्षयेन्नित्यं भयं क्वापि न जायते घटे वा स्थापयेद्देवी दीपं प्राज्वाल्य यत्नतः पूजयेज्जगतां धात्री नानागन्धोपहारकैः अदीक्षिताय नो दद्यात् कुचैलाय दुरात्मने अन्यशिष्याय दुष्टाय निन्दकाय दुरार्थिने न दद्यादिदिदं वर्म तु प्रमत्तालापशालिने दीक्षिताय कुलीनाय गुरुभक्तिरताय च शान्ताय कुलशाक्ताय शान्ताय कुलकौलिने दातव्यं तस्य देवेशि कुलवागीश्वरो भवेत् इदं रहस्यं परमं शीतलाकवचमुत्तमं गोप्यं गुह्यतमं दिव्यं
गोपनीयं स्वयोनिवत्। ॐ श्रीं ह्रीं ॐ। श्रीसूक्तम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहोये श्रीर्मा देवी जुषताम्। कां सुस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहोये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां नृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः। तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या लक्ष्मीः। उपैतु मां देवशकः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियम्। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलीतवस मे गृहे। निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः कर्णीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणीतानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदर सहोदरमिन्दिराया।
आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बहवन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाधिनिमन्मथेन मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दद्याद्दयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्भुवाः इष्टाविशिष्टमतयोऽपि अयादयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टे प्रधिष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करवेष्टिरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितिः प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतभद्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुखावसृष्ट सुर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष
लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुणतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्य विरचितं कनकधारास्तोत्रं सम्पूर्णम्। श्रीशीतलाकवचं पार्वत्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रविशारद शीतलाकवचं ब्रूहि सर्वभूतोपकारकं वद शीघ्रं महादेव कृपां कुरु ममोपरि इति देव्याः वचो श्रुत्वा क्षणं ध्यात्वा महेश्वरः उवाच वचनं प्रीत्या तत्शृणुष्व मम प्रिये शीतलाकवचं दिव्यं शृणुमत्प्राणवल्लभे। ईश्वर उवाच शीतलासार सर्वस्वं कवचं मन्त्रगर्भितं कवचं विना जपेद्यो वै नैव सिद्धयन्ति कलौ धारणादस्य मन्त्रस्य सर्वरक्षाकरन्नृणां विनियोगः कवचस्यास्य देवेशि ऋषिर्प्रोक्तो महेश्वरः छन्दोनुष्टुं कथितं च देवता शीतला स्मृता लक्ष्मीबीजं रमाशक्तिः तारं कीलकमीरितं लूताविस्फोटकादीनि शान्त्यर्थे परिकीर्तितः विनियोगः प्रकुर्वीत पठेदेकाग्रमानसः विनियोगः ॐ अस्य शीतलाकवचस्य श्रीमहेश्वर ऋषिः अनुष्टुप् छन्दः श्रीशीतला भगवती देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं लूताविस्फोटकादि शान्त्यर्थे पाठे विनियोगः ऋष्यादिन्यासः श्रीमहेश्वर ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला भगवती देवतायै नमः हृदि श्रीबीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ ॐ कीलकाय नमः पादयो लूताविस्फोटकादिशान्त्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे ध्यानम् उद्यत्सूर्यनिभां नवेन्दुमुकुटां सूर्याग्निनेत्रोज्ज्वलां नानागन्धविलेपनां मृदुतनुं दिव्याम्बरालङ्कृतां दोर्भ्यां सन्दधतीं वराभययुगं वाहे स्थितां रासभे भक्ताभीष्टफलप्रदां भगवतीं श्रीशीतलां त्वां भजे। अथ कवचमूलपाठः। ॐ शीतला पातु मे प्राणे रुनके पातु चापाने समाने झुनुकी पातु उदाने पातु मंदला व्याने च सेढला पातु मनुर्मे शांकरी तथा पातु मामिन्द्रियान् सर्वान् श्रीदुर्गा विन्ध्यवासिनी। ॐ मम पातु शिरो दुर्गा कमला पातु मस्तकं ह्रीं मे पातु भ्रुवोर्मध्ये भवानी भुवनेश्वरी पातु मे मधुमती देवी ओंकारं भ्रकुटिद्वयं नासिकां शारदा पातु तं सावर्तमसंयुतं नेत्रौ ज्वालामुखी पातु भीषणा पातु श्रुतिर्मे कपोलौ कालिका पातु सुमुखी पातु चोष्ठयोः सन्ध्ययोः त्रिपुरा पातु दन्ते च रक्तदन्तिका जिह्वां सरस्वती पातु तालुके वाग्वादिनी
कंठे पातु तु मातंगे ग्रीवायां भद्रकालिका स्कंधौ च पातु मे छिन्ना कमुके स्कंदमातरः बाहुयुग्मौ च मे पातु श्रीदेवी बगलामुखी करौ मे भैरवी पातु पृष्ठे पातु धनुर्धरी वक्षः स्थले च मे पातु दुर्गा महिषमर्दिनी हृदये ललिता पातु कुक्षौ पातु मघेश्वरी पार्श्वौ च गिरिजा पातु चान्नपूर्णा तु चोदरं नाभिं नारायणी पातु कटिं मे सर्वमङ्गला जङ्घयोर्मे सदा पातु देवी कात्यायनी पुरा ब्रह्माणि शिशनं पातु वृषणं पातु कपालिनी गुह्यं गुह्येश्वरी पातु जानुनोर्जगदीश्वरी पातु गुल्फौ तु कौमारी पादपृष्ठं तु वैष्णवी वाराही पातु पादाग्रे ऐन्द्राणी सर्वमर्मसु मार्गे रक्षतु चामुण्डा वने तु वनवासिनी जले च विजया रक्षेत् वह्नौ मे च पराजिता रणे क्षेमकरी रक्षेत् सर्वत्र सर्वमङ्गला भवानी पातु बन्धून्मे भार्या रक्षतु चाम्बिका पुत्रान् रक्षतु माहेन्द्री कन्यकां पातु शाम्भवी गृहेषु सर्वकल्याणी पातु नित्यं महेश्वरी पूर्वे कादम्बरी पातु वह्नौ शुक्लेश्वरी तथा दक्षिणे करालिनी पातु प्रेतारूढा तु नैऋते पाशहस्ता पश्चिमे पातु वायव्ये मृगवाहिनी पातु मे चोत्तरे देवी यक्षिणी सिंहवाहिनी ईशाने शूलिनी पातु ऊर्ध्वे च खगगामिनी अधस्ताद्वैष्णवी पातु सर्वत्र नारसिंहिका प्रभाते सुन्दरी पातु मध्याह्ने जगदम्बिका सायाह्ने चण्डिका पातु निशीथेऽत्र निशाचरी निशान्ते खेचरी पातु सर्वदा दिव्ययोगिनी वायौ मां पातु वेताली वाहने वज्रधारिणी सिंहासने पातु शय्यां च भगमालिनी सर्वरोगेषु मां पातु कालरात्रिस्वरूपिणी यक्षेभ्यो यक्षिणी पातु राक्षसे डाकिनी तथा भूतप्रेतपिशाचेभ्यो हाकिनी पातु मां सदा मन्त्रं मन्त्राभिचारेषु शाकिनी पातु मां सदा सर्वत्र सर्वदा पातु श्रीदेवी गिरिजात्मका इत्येतत् कथितं गुह्यं शीतला कवचमुत्तमम् फलश्रुतिः ब्रह्मराक्षसवेतालाः कूष्माण्डादानवादयः विस्फोटकभयं नास्ति पठनाद्धारणाद्यदि अष्टसिद्धिप्रदं नित्यं धारणात् कवचस्य तु सहस्रपठनात् सिद्धिः सर्वकार्यार्थसिद्धिदं तदर्धं वा पठेदेकाग्रमानसः अश्वमेधसहस्रस्य फलमाप्नोति मानवः शीतलाग्रे पठेद्यो वै देवी भक्तैकमानसः शीतला रक्षयेन्नित्यं भयं क्वापि न जायते घटे वा स्थापयेद्देवी दीपं प्राज्वाल्य यत्नतः पूजयेज्जगतां धात्री नानागन्धोपहारकैः अदीक्षिताय नो दद्यात् कुशैलाय दुरात्मने अन्यशिष्याय दुष्टाय निन्दकाय दुरार्थिने न दद्यादिदिदं वर्म तु प्रमत्तालापशालिने दीक्षिताय कुलीनाय गुरुभक्तिरताय च शान्ताय कुलशाक्ताय शान्ताय कुलकौलिने दातव्यं तस्य देवेशि कुलवागीश्वरो भवेत्
इदं रहस्यं परमं शीतलाकवचमुत्तमं गोप्यं गुह्यतमं दिव्यं गोपनीयं स्वयोनिवत्। ॐ श्रीं ह्रीं ॐ। श्रीसूक्तं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां। कांसोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां नृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः। तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या लक्ष्मीः। उपैतु मां देवशकः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलीतवस मे गृहे। निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः कर्णीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणीतानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि।
ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदर सहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रम् भूत्यैव भवेन्मम भुजङ्गशयाङ्गनायाः बहवन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमातिनि मन्मथेन मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकायाः दद्याद्दयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्भुवाः इष्टाविशिष्टमतयोऽपि अयादयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टे प्रहृष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्करवेष्टिरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितिः प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतभद्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुखावसृष्ट
सुरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुणतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्य विरचितं कनकधारा स्तोत्रं सम्पूर्णम्। श्रीशीतलाकवचं पार्वत्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रविशारद शीतलाकवचं ब्रूहि सर्वभूतोपकारकं वद शीघ्रं महादेव कृपां कुरु ममोपरि इति देव्याः वचो श्रुत्वा क्षणं ध्यात्वा महेश्वरः उवाच वचनं प्रीत्या तत्शृणुष्व मम प्रिये शीतलाकवचं दिव्यं शृणुमत्प्राणवल्लभे ईश्वर उवाच शीतलासार सर्वस्वं कवचं मन्त्रगर्भितं कवचं विना जपेद्यो वै नैव सिद्धयन्ति कलौ धारणादस्य मन्त्रस्य सर्वरक्षाकरन्नृणां विनियोगः कवचस्यास्य देवेशि ऋषिर्प्रोक्तो महेश्वरः छन्दोनुष्टुं कथितं च देवता शीतला स्मृता लक्ष्मीबीजं रमाशक्तिः तारं कीलकमीरितं लूताविस्फोटकादीनि शान्त्यर्थे परिकीर्तितः विनियोगः प्रकुर्वीत पठेदेकाग्रमानसः विनियोगः ॐ अस्य शीतलाकवचस्य श्रीमहेश्वर ऋषिः अनुष्टुप् छन्दः श्रीशीतला भगवती देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं लूताविस्फोटकादि शान्त्यर्थे पाठे विनियोगः ऋष्यादिन्यासः श्रीमहेश्वर ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला भगवती देवतायै नमः हृदि श्रीबीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ ॐ कीलकाय नमः पादयो लूताविस्फोटकादिशान्त्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे ध्यानम् उद्यत्सूर्यनिभां नवेन्दुमुकुटां सूर्याग्निनेत्रोज्ज्वलां नानागन्धविलेपनां मृदुतनुं दिव्याम्बरालङ्कृतां दोर्भ्यां सन्दधतीं वराभययुगं वाहे स्थितां रासभे भक्ताभीष्टफलप्रदां भगवतीं श्रीशीतलां त्वां भजे। अथ कवचमूलपाठः। ॐ शीतला पातु मे प्राणे रुनके पातु चापाने समाने झुनुकी पातु उदाने पातु मंदला व्याने च सेढला पातु मनुर्मे शांकरी तथा पातु मामिन्द्रियान् सर्वान् श्रीदुर्गा विन्ध्यवासिनी। ॐ मम पातु शिरो दुर्गा कमला पातु मस्तकम् ह्रीं मे पातु भ्रुवोर्मध्ये भवानी भुवनेश्वरी पातु मे मधुमती देवी ओंकारं भ्रकुटिद्वयं नासिकां शारदा पातु तमसा वर्तमसंयुतं नेत्रौ ज्वालामुखी पातु भीषणा पातु श्रुतिर्मे कपोलौ कालिका पातु सुमुखी पातु चोष्ठयोः
सन्ध्ययोः त्रिपुरा पातु दन्ते च रक्तदन्तिका जिह्वां सरस्वती पातु तालुके वाग्वादिनी कण्ठे पातु तु मातङ्गे ग्रीवायां भद्रकालिका स्कन्धौ च पातु मे छिन्ना कमुके स्कन्दमातरः बाहुयुग्मौ च मे पातु श्रीदेवी बगलामुखी करौ मे भैरवी पातु पृष्ठे पातु धनुर्धरी वक्षः स्थले च मे पातु दुर्गा महिषमर्दिनी हृदये ललिता पातु कुक्षौ पातु मघेश्वरी पार्श्वौ च गिरिजा पातु चान्नपूर्णा तु चोदरं नाभिं नारायणी पातु कटिं मे सर्वमङ्गला जङ्घयोर्मे सदा पातु देवी कात्यायनी पुरा ब्रह्माणि शिशनं पातु वृषणं पातु कपालिनी गुह्यं गुह्येश्वरी पातु जानुनोर्जगदीश्वरी पातु गुल्फौ तु कौमारी पादपृष्ठं तु वैष्णवी वाराही पातु पादाग्रे ऐन्द्राणी सर्वमर्मसु मार्गे रक्षतु चामुण्डा वने तु वनवासिनी जले च विजया रक्षेत् वह्नौ मे च पराजिता रणे क्षेमकरी रक्षेत् सर्वत्र सर्वमङ्गला भवानी पातु बन्धून्मे भार्या रक्षतु चाम्बिका पुत्रान् रक्षतु माहेन्द्री कन्यकां पातु शाम्भवी गृहेषु सर्वकल्याणी पातु नित्यं महेश्वरी पूर्वे कादम्बरी पातु वह्नौ शुक्लेश्वरी तथा दक्षिणे करालिनी पातु प्रेतारूढा तु नैऋते पाशहस्ता पश्चिमे पातु वायव्ये मृगवाहिनी पातु मे चोत्तरे देवी यक्षिणी सिंहवाहिनी ईशाने शूलिनी पातु ऊर्ध्वे च खगगामिनी अधस्ताद्वैष्णवी पातु सर्वत्र नारसिंहिका प्रभाते सुन्दरी पातु मध्याह्ने जगदम्बिका सायाह्ने चण्डिका पातु निशीथेऽत्र निशाचरी निशान्ते खेचरी पातु सर्वदा दिव्ययोगिनी वायौ मां पातु वेताली वाहने वज्रधारिणी सिंहासने पातु शय्यां च भगमालिनी सर्वरोगेषु मां पातु कालरात्रिस्वरूपिणी यक्षेभ्यो यक्षिणी पातु राक्षसे डाकिनी तथा भूतप्रेतपिशाचेभ्यो हाकिनी पातु मां सदा मन्त्रं मन्त्राभिचारेषु शाकिनी पातु मां सदा सर्वत्र सर्वदा पातु श्रीदेवी गिरिजात्मका इत्येतत् कथितं गुह्यं शीतलाकवचमुत्तमम् फलश्रुतिः ब्रह्मराक्षसवेतालाः कूष्माण्डादानवादयः विस्फोटकभयं नास्ति पठनाद्धारणाद्यदि अष्टसिद्धिप्रदं नित्यं धारणात् कवचस्य तु सहस्रपठनात् सिद्धिः सर्वकार्यार्थसिद्धिदं तदर्धं वा पठेदेकाग्रमानसः अश्वमेधसहस्रस्य फलमाप्नोति मानवः शीतलाग्रे पठेद्यो वै देवी भक्तैकमानसः शीतला रक्षयेन्नित्यं भयं क्वापि न जायते घटे वा स्थापयेद्देवी दीपं प्राज्वाल्य यत्नतः पूजयेज्जगतां धात्री नानागन्धोपहारकैः अदीक्षिताय नो दद्यात् कुचैलाय दुरात्मने अन्यशिष्याय दुष्टाय निन्दकाय दुरार्थिने न दद्यादिदिदं वर्म तु प्रमत्तालापशालिने दीक्षिताय कुलीनाय गुरुभक्तिरताय च
शान्ताय कुलशाक्ताय शान्ताय कुलकौलिने दातव्यं तस्य देवेशि कुलवागीश्वरो भवेत्। इदं रहस्यं परमं शीतलाकवचमुत्तमं गोप्यं गुह्यतमं दिव्यं गोपनीयं स्वयोनिवत्। ॐ श्रीं ह्रीं ॐ। श्रीसूक्तम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां। कां सुस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां नृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधबिल्वः। तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवशकः कीर्तिश्च मणिना सह। प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान् निर्णुत मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं। मनसः काममाकूतिं वाचः सत्यमसीमहि। पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपः सृजन्तु स्निग्धानि चिकलीतवस मे गृहे। निच देवी मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करणीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम्। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणीतानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया।
विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदर सहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बहवन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाधिनिमन्मथेन मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकाया दद्याद्दयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्भुवाः इष्टाविशिष्टमतयोऽपि अयादयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टे प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करवेष्टिरायाः गीर्देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितिः प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतभद्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे
भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुखावसृष्ट सुरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुणतर भाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्य विरचितं कनकधारा स्तोत्रं सम्पूर्णम्। श्रीशीतलाकवचं पार्वत्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रविशारद शीतलाकवचं ब्रूहि सर्वभूतोपकारकं वद शीघ्रं महादेव कृपां कुरु ममोपरि इति देव्याः वचो श्रुत्वा क्षणं ध्यात्वा महेश्वरः उवाच वचनं प्रीत्या तत्शृणुष्व मम प्रिये शीतलाकवचं दिव्यं शृणुमत्प्राणवल्लभे ईश्वर उवाच शीतलासार सर्वस्वं कवचं मन्त्रगर्भितं कवचं विना जपेद्यो वै नैव सिद्धयन्ति कलौ धारणादस्य मन्त्रस्य सर्वरक्षाकरन्नृणां विनियोगः कवचस्यास्य देवेशि ऋषिर्प्रोक्तो महेश्वरः छन्दोनुष्टुं कथितं च देवता शीतला स्मृता लक्ष्मीबीजं रमाशक्तिः तारं कीलकमीरितं लूताविस्फोटकादीनि शान्त्यर्थे परिकीर्तितः विनियोगः प्रकुर्वीत पठेत् एकाग्रमानसः विनियोगः ॐ अस्य शीतलाकवचस्य श्रीमहेश्वर ऋषिः अनुष्टुप् छन्दः श्रीशीतला भगवती देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं लूताविस्फोटकादि शान्त्यर्थे पाठे विनियोगः ऋष्यादिन्यासः श्रीमहेश्वर ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला भगवती देवतायै नमः हृदि श्रीबीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ ॐ कीलकाय नमः पादयो लूताविस्फोटकादिशान्त्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे ध्यानम् उद्यत्सूर्यनिभां नवेन्दुमुकुटां सूर्याग्निनेत्रोज्ज्वलां नानागन्धविलेपनां मृदुतनुं दिव्याम्बरालङ्कृतां दोर्भ्यां सन्दधतीं वराभययुगं वाहे स्थितां रासभे भक्ताभीष्टफलप्रदां भगवतीं श्रीशीतलां त्वां भजे। अथ कवचमूलपाठः। ॐ शीतला पातु मे प्राणे रुनके पातु चापाने समाने झुनुकी पातु उदाने पातु मंदला व्याने च सेढला पातु मनुर्मे शांकरी तथा पातु मामिन्द्रियान् सर्वान् श्रीदुर्गा विन्ध्यवासिनी। ॐ मम पातु शिरो दुर्गा कमला पातु मस्तकं ह्रीं मे पातु भ्रुवोर्मध्ये भवानी भुवनेश्वरी पातु मे मधुमती देवी ओंकारं भ्रकुटीद्वयं नासिकां शारदा पातु
तमसावर्तमसंयुतं नेत्रौ ज्वालामुखी पातु भीषणा पातु श्रुतिर्मे कपोलौ कालिका पातु सुमुखी पातु चोष्ठयोः सन्ध्ययोः त्रिपुरा पातु दन्ते च रक्तदन्तिका जिह्वां सरस्वती पातु तालुके वाग्वादिनी कंठे पातु तु मातंगे ग्रीवायां भद्रकालिका स्कन्धौ च पातु मे छिन्ना कमुके स्कन्दमातरः बाहुयुग्मौ च मे पातु श्रीदेवी बगलामुखी करौ मे भैरवी पातु पृष्ठे पातु धनुर्धरी वक्षः स्थले च मे पातु दुर्गा महिषमर्दिनी हृदये ललिता पातु कुक्षौ पातु मघेश्वरी पार्श्वौ च गिरिजा पातु चान्नपूर्णा तु चोदरं नाभिं नारायणी पातु कटिं मे सर्वमङ्गला जङ्घयोर्मे सदा पातु देवी कात्यायनी पुरा ब्रह्माणि शिशनं पातु वृषणं पातु कपालिनी गुह्यं गुह्येश्वरी पातु जानुनोर्जगदीश्वरी पातु गुल्फौ तु कौमारी पादपृष्ठं तु वैष्णवी वाराही पातु पादाग्रे ऐन्द्राणी सर्वमर्मसु मार्गे रक्षतु चामुण्डा वने तु वनवासिनी जले च विजया रक्षेत् वह्नौ मे च पराजिता रणेच्छेमकरी रक्षेत् सर्वत्र सर्वमङ्गला भवानी पातु बन्धून्मे भार्या रक्षतु चाम्बिका पुत्रान् रक्षतु माहेन्द्री कन्यकां पातु शाम्भवी गृहेषु सर्वकल्याणी पातु नित्यं महेश्वरी पूर्वे कादम्बरी पातु वह्नौ शुक्लेश्वरी तथा दक्षिणे करालिनी पातु प्रेतारूढा तु नैऋते पाशहस्ता पश्चिमे पातु वायव्ये मृगवाहिनी पातु मे चोत्तरे देवी यक्षिणी सिंहवाहिनी ईशाने शूलिनी पातु ऊर्ध्वे च खगगामिनी अधस्ताद्वैष्णवी पातु सर्वत्र नारसिंहिका प्रभाते सुन्दरी पातु मध्याह्ने जगदम्बिका सायाह्ने चण्डिका पातु निशीथेऽत्र निशाचरी निशान्ते खेचरी पातु सर्वदा दिव्ययोगिनी वायौ मां पातु वेताली वाहने वज्रधारिणी सिंहासने पातु शय्यां च भगमालिनी सर्वरोगेषु मां पातु कालरात्रिस्वरूपिणी यक्षेभ्यो यक्षिणी पातु राक्षसे डाकिनी तथा भूतप्रेतपिशाचेभ्यो हाकिनी पातु मां सदा मन्त्रं मन्त्राभिचारेषु शाकिनी पातु मां सदा सर्वत्र सर्वदा पातु श्रीदेवी गिरिजात्मका इत्येतत् कथितं गुह्यं शीतला कवचमुत्तमं फलश्रुतिः ब्रह्मराक्षसवेतालाः कूष्माण्डादानवादयः विस्फोटकभयं नास्ति पठनाद्धारणाद्यदि अष्टसिद्धिप्रदं नित्यं धारणात् कवचस्य तु सहस्रपठनात् सिद्धिः सर्वकार्यार्थसिद्धिदं तदर्धं वा पठेदेकाग्रमानसः अश्वमेधसहस्रस्य फलमाप्नोति मानवः शीतलाग्रे पठेद्यो वै देवी भक्तैकमानसः शीतला रक्षयेन्नित्यं भयं क्वापि न जायते घटे वा स्थापयेद्देवी दीपं प्राज्वाल्य यत्नतः पूजयेज्जगतां धात्री नानागन्धोपहारकैः अदीक्षिताय नो दद्यात् कुशैलाय दुरात्मने
अन्यशिष्याय दुष्टाय निन्दकाय दुरार्थिने न दद्यादिदं वर्म तु प्रमत्तालापशालिने दीक्षिताय कुलीनाय गुरुभक्तिरताय च शान्ताय कुलशाक्ताय शान्ताय कुलकौलिने दातव्यं तस्य देवेशि कुलवागीश्वरो भवेत् इदं रहस्यं परमं शीतलाकवचमुत्तमं गोप्यं गुह्यतमं दिव्यं गोपनीयं स्वयोनिवत्। ॐ श्रीं ह्रीं ॐ श्रीसूक्तं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कां सुस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां नृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु या अन्तरायाश्च बाह्या लक्ष्मीः उपैतु मां देवशकः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे शुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीः श्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिकलीतवस मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः कर्णीं यष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। श्रीकनकधारास्तोत्रम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणीतानि गतागतानि
मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्ध मिन्दीवरोदर सहोदरमिन्दिराया आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनाया बहवन्तरे मधुजिताश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदालिललितो रसिकैटभारेर्धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमतः किल यत्प्रभावान् माङ्गल्यभाजि मधुमाधिनिमन्मथेन मय्यापतित्तदिह मन्थरमीक्षणार्धम् मन्दालसं च मकरालय कन्यकाया दद्याद्दयानुपवनो द्रविडाम्बुधारा मस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्भुवाः इष्टाविशिष्टमतयोऽपि अयादयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टे प्रहृष्टकमलोदरदीप्तिरिष्टाम् पुष्टिं कृषिष्ट मम पुष्करवेष्टिरायाः गिर्देवतेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितिः प्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरुस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतभद्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासना विधि सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैस्त्वां मुरारिहृदयेश्वरीं भजे
सरसिजनिलये सरोजहस्ते धवलतमांशुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् दिग्गस्तिभिः कनककुम्भमुखावसृष्ट सुरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः स्तुवन्ति ये स्तुतिभिर्मुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुणतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः। श्रीमच्छङ्कराचार्य विरचितं कनकधारास्तोत्रं सम्पूर्णम्। श्रीशीतलाकवचं पार्वत्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रविशारद शीतलाकवचं ब्रूहि सर्वभूतोपकारकं वद शीघ्रं महादेव कृपां कुरु ममोपरि इति देव्याः वचो श्रुत्वा क्षणं ध्यात्वा महेश्वरः उवाच वचनं प्रीत्या तत्शृणुष्व मम प्रिये शीतलाकवचं दिव्यं शृणुमत्प्राणवल्लभे ईश्वर उवाच शीतलासार सर्वस्वं कवचं मन्त्रगर्भितं कवचं विना जपेद्यो वै नैव सिद्धयन्ति कलौ धारणादस्य मन्त्रस्य सर्वरक्षाकरन्नृणां विनियोगः कवचस्यास्य देवेशि ऋषिर्प्रोक्तो महेश्वरः छन्दोनुष्टुं कथितं च देवता शीतला स्मृता लक्ष्मीबीजं रमाशक्तिः तारं कीलकमीरितं लूताविस्फोटकादीनि शान्त्यर्थे परिकीर्तितः विनियोगः प्रकुर्वीत पठेदेकाग्रमानसः विनियोगः ॐ अस्य शीतलाकवचस्य श्रीमहेश्वर ऋषिः अनुष्टुप् छन्दः श्रीशीतला भगवती देवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं लूताविस्फोटकादि शान्त्यर्थे पाठे विनियोगः ऋष्यादिन्यासः श्रीमहेश्वर ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशीतला भगवती देवतायै नमः हृदि श्रीबीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ ॐ कीलकाय नमः पादयो लूताविस्फोटकादिशान्त्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे ध्यानम् उद्यत्सूर्यनिभां नवेन्दुमुकुटां सूर्याग्निनेत्रोज्ज्वलां नानागन्धविलेपनां मृदुतनुं दिव्याम्बरालङ्कृतां दोर्भ्यां सन्दधतीं वराभययुगं वाहे स्थितां रासभे भक्ताभीष्टफलप्रदां भगवतीं श्रीशीतलां त्वां भजे। अथ कवचमूलपाठः। ॐ शीतला पातु मे प्राणे रुनके पातु चापाने समाने झुनुकी पातु उदाने पातु मंदला व्याने च सेढला पातु मनुर्मे शांकरी तथा पातु मामिन्द्रियान् सर्वान् श्री दुर्गा विन्ध्यवासिनी। ॐ मम पातु शिरो दुर्गा कमला पातु मस्तकम् ह्रीं मे पातु भ्रुवोर्मध्ये भवानी भुवनेश्वरी
पातु मे मधुमती देवी ओङ्कारं भ्रकुटिद्वयं नासिकां शारदा पातु तमसा वर्तमसंयुतं नेत्रौ ज्वालामुखी पातु भीषणा पातु श्रुतिर्मे कपोलौ कालिका पातु सुमुखी पातु चोष्ठयोः सन्ध्ययोः त्रिपुरा पातु दन्ते च रक्तदन्तिका जिह्वां सरस्वती पातु तालुके वाग्वादिनी कण्ठे पातु तु मातङ्गे ग्रीवायां भद्रकालिका स्कन्धौ च पातु मे छिन्ना कमुके स्कन्दमातरः बाहुयुग्मौ च मे पातु श्रीदेवी बगलामुखी करौ मे भैरवी पातु पृष्ठे पातु धनुर्धरी वक्षः स्थले च मे पातु दुर्गा महिषमर्दिनी हृदये ललिता पातु कुक्षौ पातु मघेश्वरी पार्श्वौ च गिरिजा पातु चान्नपूर्णा तु चोदरं नाभिं नारायणी पातु कटिं मे सर्वमङ्गला जङ्घयोर्मे सदा पातु देवी कात्यायनी पुरा ब्रह्माणि शिशनं पातु वृषणं पातु कपालिनी गुह्यं गुह्येश्वरी पातु जानुनोर्जगदीश्वरी पातु गुल्फौ तु कौमारी पादपृष्ठं तु वैष्णवी वाराही पातु पादाग्रे ऐन्द्राणी सर्वमर्मसु मार्गे रक्षतु चामुण्डा वने तु वनवासिनी जले च विजया रक्षेत् वह्नौ मे च पराजिता रणे क्षेमकरी रक्षेत् सर्वत्र सर्वमङ्गला भवानी पातु बन्धून्मे भार्या रक्षतु चाम्बिका पुत्रान् रक्षतु माहेन्द्री कन्यकां पातु शाम्भवी गृहेषु सर्वकल्याणी पातु नित्यं महेश्वरी पूर्वे कादम्बरी पातु वह्नौ शुक्लेश्वरी तथा दक्षिणे करालिनी पातु प्रेतारूढा तु नैऋते पाशहस्ता पश्चिमे पातु वायव्ये मृगवाहिनी पातु मे चोत्तरे देवी यक्षिणी सिंहवाहिनी ईशाने शूलिनी पातु ऊर्ध्वे च खगगामिनी अधस्ताद्वैष्णवी पातु सर्वत्र नारसिंहिका प्रभाते सुन्दरी पातु मध्याह्ने जगदम्बिका सायाह्ने चण्डिका पातु निशीथेऽत्र निशाचरी निशान्ते खेचरी पातु सर्वदा दिव्ययोगिनी वायौ मां पातु वेताली वाहने वज्रधारिणी सिंहासने पातु शय्यां च भगमालिनी सर्वरोगेषु मां पातु कालरात्रिस्वरूपिणी यक्षेभ्यो यक्षिणी पातु राक्षसे डाकिनी तथा भूतप्रेतपिशाचेभ्यो हाकिनी पातु मां सदा मन्त्रं मन्त्राभिचारेषु शाकिनी पातु मां सदा सर्वत्र सर्वदा पातु श्रीदेवी गिरिजात्मका इत्येतत् कथितं गुह्यं शीतला कवचमुत्तमं फलश्रुतिः ब्रह्मराक्षसवेतालाः कूष्माण्डादानवादयः विस्फोटकभयं नास्ति पठनाद्धारणाद्यदि अष्टसिद्धिप्रदं नित्यं धारणात् कवचस्य तु सहस्रपठनात् सिद्धिः सर्वकार्यार्थसिद्धिदं तदर्धं वा पठेदेकाग्रमानसः अश्वमेधसहस्रस्य फलमाप्नोति मानवः शीतलाग्रे पठेद्यो वै देवी भक्तैकमानसः शीतला रक्षयेन्नित्यं भयं क्वापि न जायते घटे वा स्थापयेद्देवी दीपं प्राज्वाल्य यत्नतः पूजयेज्जगतां धात्री
नानागन्धोपहारकैः अदीक्षिताय नो दद्यात् कुचैलाय दुरात्मने अन्यशिष्याय दुष्टाय निन्दकाय दुरार्थिने न दद्यादिदिदं वर्म तु प्रमत्तालापशालिने दीक्षिताय कुलीनाय गुरुभक्तिरताय च शान्ताय कुलशाक्ताय शान्ताय कुलकौलिने दातव्यं तस्य देवेशि कुलवागीश्वरो भवेत् इदं रहस्यं परमं शीतलाकवचमुत्तमं गोप्यं गुह्यतमं दिव्यं गोपनीयं स्वयोनिवत्। ॐ श्रीं ह्रीं ॐ श्री ईश्वर पार्वती संवादे शक्तियामले शीतला कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ दुर्गे।